दक्षो विरिञ्चितनयोतमनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावं। यज्जन्मनि प्रमुदिताः कृततुर्यघोषाः पुष्पोत्करान् प्रववृषोर्नुनुवोः सुरौघाः। दैत्यं सहस्रकवचं कवचैपरीतं साहस्रवत्सरतपः समराभिलव्यैः। पर्यायनिर्मिततपः समरो भवन्तौ शेष्ट्यैककङ्कटममुं नहतां सलीलम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् भदरिकाश्रममध्यवासीः। शक्रोधते शमतपो बलनिस्सहात्मा दिव्यांगना परिवृतं प्रजिघायमारम्। कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः। विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयात जगदे मृदुहासभाजे। भीत्यालमङ्गजवसन्तसुराङ्गनावो मुन्मानसं त्विहजुषध्वमिति ब्रुवाणः। त्वं विस्मयेन परितस्तुवतामतैषां प्रादर्शयस्व परिचारककातराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः। दत्तां त्वया च जगृहुस्त्रपयैव सर्वासि गर्वशमनी पुनरोर्वशीं ताम्। दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात्। एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णस्तनोस्त्वमेव। दक्षस्तु धातुरतिलालनया रजोन्धो नात्यादृतस्त्वयि च कष्टमशान्तिरासीत्। येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे स वैरपि शुने स्वसुतां व्यमानीम्। क्रुद्धेशमद्दितमखः स तु क्रुद्धशीर्षो देवप्रसादितहराधतलब्धजीवः। त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। दक्षो विरिञ्चितनयोतमनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश